सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भवेत् को मुक्तिदायकः। आसीत् कश्चन नृपतिः। नीतिसम्पन्नाः उपदेशाः कथाः च श्रुताः चेत् मम प्रगतिः अवश्यं भवेत् इति विचिन्त्य तेन कश्चन पण्डितः नियुक्तः। पण्डितः प्रतिदिनं घण्टां यावत् उपदेशकथादिकं श्रावयति स्म। एतदर्थं नृपतिः पण्डिताय प्रतिमासं 5,000 रूप्यकाणि वेतनरूपेण यच्छति स्म। एषः उपक्रमः 5 वर्षाणि यावत् प्राचलत्। एकस्मिन् दिने नृपतिः पण्डितम् अवदत्, पण्डितवर्य, 5 वर्षेभ्यः भवान् प्रतिदिनं रुचिराः कथाः, उत्कृष्टान् उपदेशान् च श्रावयति। तथापि मयि कापि प्रगतिः न जाता। मम क्रोधशीलतादयः न अपगताः, मनस्संयमः वा न प्राप्तः। अतः मम प्रश्नः, एतस्य उपक्रमस्य अनुवर्तनं करणीयं किम् इति। भवान् मासाभ्यन्तरे अस्य उपक्रमस्य सफलताविषये माम् अवगमयेत्, अन्यथा भवान् सेवामुक्तः करिष्यते मया। एतस्य श्रवणात् पण्डितः चिन्ताक्रान्तः अभवत्। अग्रे मम कुटुम्बस्य का गतिः भवेत् इति। भृशं चिन्तयित्वा अपि पण्डितः कमपि परिहारं न प्राप्नोत्। तेषु एव दिनेषु कश्चन साधुमहाराजः तं ग्रामम् आगतः। पण्डितः तं दृष्ट्वा स्वस्य व्यथाम् अकथयत्। साधुमहाशयः अवदत्, किञ्चित्कालं यावत् त्वं मां स्वशिष्यं मन्यस्व, ततः नृपतिम् उपसर्प्य वद, मम शिष्यः भवतः प्रश्नस्य योग्यम् उत्तरं यच्छति इति। अग्रे यथोचितम् अहं करिष्यामि इति। पण्डितः एतत् अङ्गीकृत्य शिष्येण सह राजमन्दिरम् अगच्छत्। शिष्यः नृपतिं प्रणम्य अवदत्, महाराज, अहं भवतः प्रश्नस्य यथोचितम् उत्तरं दास्यामि। तदर्थं घण्टां यावत् नृपतिपदं मह्यं दीयताम्। नृपतिः एतत् अङ्ग्यकरोत्, सिंहासनात् अवातरत् च। सिंहासने उपविष्टवान् शिष्यः भटान् आज्ञापितवान्, आनीयतां दृढं रज्जुद्वयम्। एकया रज्ज्वा पण्डितस्य हस्तपादं समग्रं शरीरं च दृढतया बध्यताम्। अन्यया रज्ज्वा नृपतिः अपि तथैव बध्यताम्। महत् आश्चर्यम् अनुभवन्तः अपि भटाः सिंहासने उपविष्टवतः आदेशं यथावत् पालितवन्तः। पश्चात् शिष्यः पण्डितम् अवदत्, पण्डितवरेण्य, नृपतिं बन्धमुक्तं कुरु। पण्डितः अवदत्, कथं मोचयेयम्? अहं स्वयं बद्धः अहं कथम् अन्यं बन्धनात् मोचयेयम्? पश्चात् शिष्यः नृपतिम् अवदत्, मोचय पण्डितवरेण्यम्। नृपतिः अपि अवदत्, बद्धः अहं कथम् अन्यं मोचयितुं शक्नुयाम्? तदा शिष्यः अवदत्, सत्यं, स्वयं मुक्तः एव बद्धं मोचयितुं शक्नुयात्। पण्डितवरेण्यः स्वयं न धनमुक्तः, क्रोधमुक्तः, कामनामुक्तः वा। एवं स्थिते वराकः सः नृपतिं कथं मोचयितुं शक्नुयात्? लज्जितः खिन्नः च पण्डितः आत्मानं बन्धमुक्तं कर्तुं साधनां प्रारभत।